अथ अङ्गारककवचम्। ॐ अस्य श्री अङ्गारककवच महामन्त्रस्य विरूपाक्ष ऋषिः, अनुष्टुप् छन्दः, अङ्गारको देवता, अं बीजं, शं शक्तिः, रं कीलकं, मम अङ्गारकप्रसाद सिद्ध्यर्थे जपे विनियोगः। करन्यासः। आं अङ्गुष्ठाभ्यां नमः, ईं तर्जनीभ्यां नमः, ॐ मध्यमाभ्यां नमः, ऐं अनामिकाभ्यां नमः, औं कनिष्ठिकाभ्यां नमः, अह करतलकरपृष्ठाभ्यां नमः। अङ्गन्यासः। आं हृदयाय नमः, ईं शिरसे स्वाहा, ॐ शिखायै वषट्, ऐं कवचाय हुं, ॐ नेत्रत्रयाय वौषट्, अह अस्त्राय फट्, भूर्भुवः सुवरोमिति दिग्बन्धः। ध्यानम्। नमाम्यङ्गारकं देवं रक्ताङ्गं वरभूषणं चतुर्भुजं मेषवाहं वरदं च वराकृतिं शक्तिशूलगदा खड्गं ज्वालापुञ्जोर्ध्वकेशकं मेरुं प्रदक्षिणं कृत्वा सर्वदैवाप्तसिद्धिदम्। अथ कवचम्। अङ्गारकः शिरो रक्षेन्मुखं वै धरणीसुतः, कर्णौ रक्ताम्बरः पातु नेत्रे मे रक्तलोचनः, नासिकां मे शक्तिधरः, कण्ठं मे पातु भौमकः, भुजौ तु रक्तमाली च, हस्तं शूलधरस्तथा, चतुर्भुजो मे हृदयं कुक्षिरोगापहारकः, कटिं मे भूसुतः पातु पादौ भौमः सदा मम, सर्वाणि यानि चाङ्गानि रक्षेन्मे मेषवाहनः। फलश्रुतिः। य इदं कवचं दिव्यं सर्वशत्रुविनाशनं भूतप्रेतपिशाचानां नाशनं सर्वसिद्धिदं सर्वरोगहरं चैव सर्वसम्पत्प्रदं शुभं भुक्तिमुक्तिप्रदं नृणां सर्वसौभाग्यवर्धनं ऋणबन्धविमोकं च सत्यमेव न संशयः। स्तोत्रपाठं तु संकुर्यात् देवस्याग्रे समाहितः। रक्तगन्धाक्षतैः पुष्पैः धूपदीपगुलोदनैः मङ्गलं पूजयित्वा तु मङ्गलाहनि सर्वदा। ब्राह्मणान् भोजयेत् पश्चात् चतुरो द्वादशाथवा अनेन विधिना यस्तु कृत्वा व्रतमनुत्तमं व्रतं तदेतत् कुर्वीत सप्तवारेषु वा यदि तस्य शस्त्राण्युत्पलानि वह्निः स्याच्चन्द्रशीतलः। न चैव व्यधयन्त्येनं मृगपक्षिगजादयः। महान्धतमसि प्राप्ते मार्ताण्डस्योदयादिव विलयं यान्ति पापानि शतजन्मार्जितानि वै।